మనం తెలుసుకుని కార్యక్రమాన్ని మనం ఆచరింపజేసుకుంటూ వస్తూ ఉండాలి. మనం ఓం శ్రీ గోమాత్రే నమో నమః. గోపూజని శాస్త్రోక్తంగా షోడశోపచార విధులతో ఋగ్వేదయుక్త గోసూక్త పారాయణతో మనం గోపూజాది కార్యక్రమాన్ని ముగించుకుని శ్రీ సత్యసాయి ప్రేమతరు కార్యక్రమంలో భాగంగా ప్లాంటేషన్ ఆఫ్ సాప్లింగ్స్, చిన్న చిన్న మొక్కల్ని మనం నాటుతూ వస్తూ ఉంటాం. వృక్షవాటిక వద్ద ఆ యొక్క సాప్లింగ్స్ మనం ప్లాంటేషన్ జరుగుతుంది. వారికి సహకరిస్తూ శ్రీ సత్యసాయి సేవా సమితి గూడు इमं यज्ञमश्विनो पतिर्दिवा तु यजमानं निर्दान् उरुभ्यजानो महिषस्य प्रमृडयेषां सरदं परे क्षीरदायै नमो नमः. धर्मभूयां धूममाग्रापयामि धूमं दर्शयामि. ओम वनस्पतिर्भवेद्दिव्यै नानागन्धैः सुसंयुतः आध्वर्यम्. ओम श्री गोमात्रे नमो नमः. दिव्यश्री पादयो पाद्यं समर्पयामि, हस्तयो अर्घ्यं समर्पयामि, मुखे हासमनिर्य అవునా ఆయన చెప్పాడు పాదాలకు సమర్పయామి. ఓం శ్రీ గోమహాలక్ష్మీ సమర్పయామి. ఓం నమో భగవతాయ ప్రసన్న వస్త్రం చాలు చాలు మహాలక్ష్మీ పరదేవతాయ నమో నమః. శ్రీ వస్త్రం సమర్పయామి. దివ్యశ్రీ దివ్యశ్రీ చందనం సమర్పయామి. హరిద్రాచూర్ణం సమర్పయామి. शांति शांति. नमो देव्यै नमो नमः. गावं बीजस्वरूपाय नमस्ते जगदाम्बिके. नमो राधा महादेव्यै विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मी प्रचोदयात्. ओम श्री गोमात्रे नमो नमः. सुवनी सर्वोपचारा न्यूनं सम्पूर्णतां याति सद्यो वन्दे गोमातरं. मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरं यत्पूजितं मया देवा परिपूर्णम्. ओम श्री गोमहालक्ष्मी सुप्रीता सुप्रसन्ना वरदो भवतु. ओम श्री गोमात्रे नमो नमः. प्रसादं शिरसा गृह्णातु. ఏకవార ప్రదక్షిణ చేయడమ్మా. ఒకే ఒక ప్రదక్షిణాన్ని కుదిరితే కుదరని పక్షంలో తదుపరి మనం నిర్వహించుకోబోతున్నాం. శ్రీ సత్యసాయి ప్రేమతరు కార్యక్రమంలో భాగంగా నమస్కారంతో కార్యక్రమాన్ని ముగిస్తాం. యాని కాని చ పాపాని జన్మాంతరకృతాని చ తాని తాని ప్రణశ్యంతి ప్రదక్షిణం పదే పదే తథాస్తు. ఏకవార ప్రదక్షిణ నమస్కారాన్ సమర్పయామి. ఉరసా శిరసా దృష్ట్యా మనసా వచసా తదా పద్భ్యాం కరా
महालक्ष्मी स्वरूपंगा भाविस्तू भूमिని అందిస్తూ ఓం భూర్భువస్సువః నమాయ స్వాహా ఓం ధ్యానాయ స్వాహా ఓం గుణానాయ స్వాహా ఓం ధమానాయ స్వాహా ఓం బ్రహ్మణే స్వాహా ब्रह्मणे शरीरगं हृदये अहमृदे ओषधवनस्पतयो मे दोषस्थिताः हृदयं मयि अमृतं ब्रह्मणस्पत आनशृण्वन् नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजभिर्भाजिनीवती ये नाम वित्र्यवत् गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् अम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः मुहूर्तो अस्तु तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव शिवसायि प्रभो देङ्गयुग्मं स्मरामि यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रेर्विजयो भूतिर्ध्रुवा नेतिर्मतिर्मम अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषं तमजं नित्यं भजामि शरणं येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरश्यामो हृदयस्थो जनार्दन लोकाभिरामं श्रीरामं भूयो सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते गमनार्थं तु राक्षसां कुरु घण्टारवं तत्र देवताह्वानलाञ्छनम् ॐ मम मित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरे पुण्डरीकाक्ष ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ वासुदेवाय नमः ॐ प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ पुरुषोत्तमाय नमः ॐ अलोक्षजाय नमः ॐ नारसिंहाय नमः ॐ अच्युताय नमः ॐ जनार्दनाय नमः ॐ उपेन्द्राय नमः ॐ हरये नमः ॐ श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः ये तेषामवरोधेन ब्रह्मकर्मसमारभे अपसर्पन्तु ये भूता भूमिसंस्थिताः ये भूता विघ्नकर्तारः ते नश्यन्तु शिवाग्नया शंचमे ओम शांति
नमस्ते रुद्रमन्यव उतो दैशवे नमः अस्तु तन्मने बाहुभ्यामुदते नमः या दैश शिवतमा शिवं बभूवते तनुः शिवशस्तवे शिवाङ्गिरित्रतां गुरुवाहिगुं पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्चावदामधे सर्वमिज्जगद यक्ष्मगुं सुमनासत् अद्य वोचदति भक्ता प्रथमो दैव्योऽभिषक् हरिगस्य सर्वाच्यम्बर्यन् सर्वाश्चयादुधान्यः साम्रो अरुण उदभप्रत्सु मङ्गलः देवागुं रुद्राभिदो दिक्षु श्रिता सहस्रशो वैशागुं भेदयीमहे अदो पदर्पदिनेन क्रीभो विलोहितः उदयनं लोपादृशन्नदहार्यः उदयनं विश्वाभूतानिदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीरुषे अदो ये अद्य तत्त्वानो अन्येभ्यो करन्नमः प्रत्यदन्वनत्वं वयोरान्योज्य राजनेहत्त इषमपराता भगवो मका प्रत्यदन्वं सहस्राक्षसरेश्वरे शय्यानामुका शिवो न सुमनामवा विच्छन्दनं कपत्तिनो विसर्यो वानुमामुक्ता शन्नस्येषम आपुरस्य निषङ्गतिः या देहे निर्दुर्गमान्ते भौमते नरो यास्मान् विश्वतत्त्वमयत्वया वैपुजा नमस्ते अस्वायुधाय नाथनाय कृष्णवे भोज्यानन्दते नमो बाहुभ्यां नमदन्वने परितेतन्वनो हेतिरस्मानुयत्रिकमकाय त्रिपुरात्रकाय त्रिकार्तिकालाय कालाग्निरुद्राय श्रीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनाये निशान्यपदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः सत्पिञ्जराय तिलेपदे पदेयां पदये नमो नमो तत्पुरुषाय विद्याधिरेन्द्रायां पदये नमो नमो हरिकेशाय पवीतिने पुष्टानां पदये नमो नमो भवस्य हेते जगदां पदये नमो नमो रुद्राय क्षेत्राणां पदये नमो नमः सूताय हन्त्याय वनानां पदये नमो नमो रोहिताकृष्णपदये वृक्षाणां पदये नमो नमो कृष्णदेवाणिदाय भो नमः उगणाभ्यर्थगुंहतीभ्यश्च भो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च भो नमो महद्भ्यः शृङ्गलकेभ्यश्च भो नमो रदिभ्यो हृदेभ्यश्च भो नमो रदेभ्यो हृदेभ्यश्च भो नमो शेषमते च नमो रस्वाय च वामनाय च नमः ऊर्ध्याय च वस्वन्याय च नमः श्रोत्रस्याय च वेद्याय भोजाम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः सोऽप्यावधान्याय च नमो वन्दे नमः श्रीक्षेश भेषायुधिने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च पत्याय च नमः कात्याय च नीत्याय च नमः श्रुत्याय च सरस्याय च नमो आद्याय नमो मेघ्याय च विद्युत्याय च नमः ईक्रियाय च दप्याय च नमो वात्याय हर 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 ॐ नमः सोमाय च रुद्राय च नमः साम्राय च रुणतये च नमः उग्राय भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्द्रे च हनीयते च नमो वृक्षेभ्यो नमः साराय नमः शम्भवे च मयो नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमः सेव्याय च गोल्याय च नमः पार्याय च वार्याय च नमः प्रधरणाय दोत्तरणाय च नमः आचार्याय च लाभ्याय च नमः शिष्याय च वेद्याय च नमः शिखाय च प्रपद्याय च नमः किकुंशिलाय च क्षयनाय च नमः कपत्तिने च पवद्भिर्येभ्यो देवानागुं हृदयेभ्यो मध्येभ्यः नाले अन्दरस्पदे दरिद्रमो ये शान्तिञ्जनामवतु याते रुद्रशिवाधनो शिवस्य वेषदेतकानो मृडजीवसे विभागन् रुद्राय तपसे कवर्तिने क्षयद्वेराय प्रवरामहे मतिं यथा न शमशत्रिपदे चतुष्पदे विश्वक्षयद्वेराय नमसा विधेमते यच्छञ्जयोश्च मनुरायते पिता ददश्यामदवरुद्रप्रणीतो मानो महान्तमुदमानो अर्पकं मान अक्षन्तमुदमान अक्षितं मानो भले पितरं मोदमायच्छत्रिवधाः सुहिश्रुतङ्गर्तदञ्युवानं मृगन्न भीममुपहत्रमुग्रं वेषस्य दुर्पदिनकायोः एडष्टमशिवतमशिवो नः सुमना भव रमे वृक्षायुधन्निधाय कृत्रिं वसानाचरपिनाकं विलप्रदागहिरिदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगं हेतयोन्यमस्मन्निव पद्रुता सहस्राणि सहस्रदा बाहुवोत्सव हेतयः सहस्राणि सहस्रशो ए रुद्रा अधिभूम्या देशागुं सहस्रयोजने वदन्वानि तन्मसि अस्मिन् महत्यर्णवे एन्तरिक्षे भव अदे ग्रीवा श्रीगण्डा आश्रवा क्षमाचरा
नीलग्रीवा श्रीकण्ठादिवगं रुद्रा उपश्यिताः ये पदाम्पति रक्षय ऐलवृदा यप्युदः नमो रुद्रेभ्यो ए पृथिव्याङ्गे एन्तरिक्षे ए दिवि एषामन्नं वातो वर्षविषभस्तेभ्यो दशप्राचे दशप्रदेशेर्दशोदेशेर्दशोद्वासेभ्यो नमस्ते नो मृडयन्तु तेयं विष्मो यस्य नोद्वेषितं भोजं मे ददामि पूर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् रुद्रो अग्नव्यो अप्रियोषदेशयो रुद्रो विश्वापुरादिवेशसन्वै रुद्राय नमोऽस्तु ॐ शान्ति शान्ति शान्तिः यश्च मे वयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वश्यश्च मे यशश्च मे वकश्च मे द्रविणञ्च मे यन्ताच मे धत्ताच मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविश्च मे नास्त्रञ्च मे श्रोश्च मे प्रतोश्च मे शीलञ्च मे लयश्च मृतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवादिश्च मे दीर्घायुष्मञ्च मे रमित्रञ्च मे वयञ्च मे सुगञ्च मे शयनञ्च मे सुषा च मे सुदिनं च मे ऊर्च मे ॐ शान्ति शान्ति शान्तिः नमो भगवते शान्ति